श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। सुकेशा च भारद्वाजशैब्यश्च सत्यकामः सौर्यायनी च गार्ग्यः कौसल्यश्चाश्वलायनः। भार्गवो वैदर्भिः कबन्धी कात्यायनः। ते हैते ब्रह्मपरा ब्रह्मनिष्ठाः परं ब्रह्म अन्वेषमाणाः। एषः वै तत्सर्वं वक्ष्यतीति तेह समित्पाणयो भगवन्तं पिप्पलादमुपसन्नाः। तान् हस ऋषिरुवाच भूय एव तपसा ब्रह्मचर्येण श्रद्धया संवत्सरं संवत्स्यथा। यथा कामं प्रश्नान् पृच्छत यदि विज्ञास्यामः सर्वं हवो वक्ष्याम इति। अथ कबन्धी कात्यायनमुपेत्य पप्रच्छ भगवन् कुतो हवा इमाः प्रजाः प्रजायन्त इति। तस्मै सहोवाच प्रजाकामो वै प्रजापतिः स तपोतप्यतः तपस्तप्त्वा समिथुनमुत्पादयते रयिं च प्राणं चेत्येतौ मे बहुधा प्रजाः करिष्यत इति। आदित्यो ह वै प्राणो रयिरेव चन्द्रमा रयिर्वा एतत्सर्वं यन्मूर्तं चामूर्तं च तस्मान्मूर्तिरेव रयिः। अथादित्य उदयन् यत् प्राचीन् दिशं प्रविशति तेन प्राच्यान् प्राणान् रश्मिषु सन्निधत्ते। यद्दक्षिणाय यत्प्रतीची यदुदीची यदधो यदूर्ध्वं यदन्तरादिशो यत्सर्वं प्रकाशयति तेन सर्वान् प्राणान् रश्मिषु सन्निधत्ते। स एष वैश्वानरो विश्वरूपः प्राणोऽग्निरुदयते। तदेतदृचाभ्युक्तम् विश्वरूपं हरिणं जातवेदसं परायणं ज्योतिरेकं तपन्तम्। सहस्ररश्मिः शतधा वर्तमानः प्राणः प्रजानामुदयत्येष सूर्यः। संवत्सरो वै प्रजापतिस्तस्यायने दक्षिणं चोत्तरं च। तद्येह वै तदिष्टापूर्ते कृतमित्युपासते ते चान्द्रमसमेव लोकमभिजयन्ते। त एव पुनरावर्तन्ते तस्मादेतऋषयः प्रजाकामा दक्षिणं प्रतिपद्यन्ते। एषः वै रयिर्यः पितृयाणः। अथोत्तरेण तपसा ब्रह्मचर्येण श्रद्धया विद्ययात्मानमन्विष्य आदित्यमभिजयन्ते। एतद्वै प्राणानामायतनमेतदमृतमभयमेतत्परायणमेतस्मान्न पुनरावर्तन्त इत्येष निरोधः। तदेष श्लोकः। पञ्चपादं पितरं द्वादशाकृतिं दिवाहुः परे अर्थे पुरीषिणम्। अथे मे अन्यवुपरे विचक्षणं सप्तचक्रे षडर आहुरर्पितमिति। मासो वै प्रजापतिस्तस्य कृष्णपक्ष एव रयिः शुक्लः प्राणः। तस्मादेतऋषयः शुक्ल इष्टं कुर्वन्तीतर इतरस्मिन्। अहोरात्रो वै प्रजापतिस्तस्याहरेव प्राणो रात्रिरेव रयिः। प्राणं वा एते प्रस्कन्दन्ति ये दिवारत्या संयुज्यन्ते ब्रह्मचर्यमेव तद्यद्रात्रौ रत्या संयुज्यन्ते।
अन्नं वै प्रजापतिस्ततो ह वै तद्रेतस्तस्मादिमाः प्रजाः प्रजायन्त इति तद्येह वै तत्प्रजापतिव्रतं चरन्ति ते मिथुनमुत्पादयन्ते तेषामेवैष ब्रह्मलोको येषां तपो ब्रह्मचर्यं येषु सत्यं प्रतिष्ठितम् तेषामसौ विरजो ब्रह्मलोको न येषु जिह्ममनृतन्न माया चेति। ॐ अथ हैनं भार्गवो वैदर्भ्यः पप्रच्छा भगवन् कत्येव देवाः प्रजां विधारयन्ते कतरगे तत्प्रकाशयन्ते कः पुनरेषां वरिष्ठ इति तस्मै सहोवाचाकाशो हवा एष देवो वायुरग्निरापः पृथिवी वाङ्मनश्चक्षुश्रोत्रं च ते प्रकाश्याभिवदन्ति वयमेतद्बाणमवष्टभ्य विधारयामः तान् वरिष्ठः प्राणमुवाच मा मोहमापद्यथा अहमेवैतत्पञ्चधा आत्मानं प्रविभज्य एतद्बाणमवष्टभ्य विधारयामीति ते अश्रद्दधाना बभूवुः सोऽभिमानादूर्ध्वमुत्क्रामत गिवा तस्मिन्नुत्क्रामत्यथेतरे सर्व एव उत्क्रामन्ते तस्मिंश्च प्रतिष्ठमाने सर्व एव प्रातिष्ठन्ते तद्यथा मक्षिका मधुकरराजानमुत्क्रामन्तं सर्वा एव उत्क्रामन्ते तस्मिंश्च प्रतिष्ठमाने सर्वा एव प्रातिष्ठन्ते एवं वाङ्मनश्चक्षुश्रोत्रं च ते प्रीताः प्राणं स्तुन्वन्ति एषोऽग्निस्तपत्येष सूर्य एष पर्जन्यो मघवानेष वायुः एष पृथिवीरयिर्देवः सदसच्चामृतं च यद् अरायव रथनाभौ प्राणे सर्वं प्रतिष्ठितम् ऋचो यजोगुंषि सामानि यज्ञः क्षत्रं ब्रह्म च प्रजापतिश्चरसि गर्भे त्वमेव प्रतिजायसे तुभ्यं प्राणप्रजास्त्विमा बलिं हरन्ति यः प्राणैः प्रतितिष्ठसि देवानामसि वह्नितमः पितॄणां प्रथमा स्वधा ऋषीणां चरितं सत्यमथर्वाङ्गिरसामसि इन्द्रस्त्वं प्राणतेजसा रुद्रोऽसि परिरक्षिता त्वमन्तरिक्षे चरसि सूर्यस्त्वं ज्योतिषां पतिः यदा त्वमभिवर्षस्य थेमाः प्राणते प्रजाः आनन्दरूपास्तिष्ठन्ति कामायान्नं भविष्यतीति भ्रात्यस्त्वं प्राणैकऋषिरत्ता विश्वस्य सत्पतिः वयमाद्यस्य दातारः पिता त्वं मातरिश्वनः या ते तनूर्वाचि प्रतिष्ठिता या श्रोत्रे या च चक्षुषी या च मनसि सन्तता शिवान्तां कुरु मोत्क्रमीः प्राणस्येदं वशे सर्वं त्रिदिवे यत्प्रतिष्ठितम् मातेव पुत्रान् रक्षस्व श्रीश्च प्रज्ञाञ्च विधेहि न इति अथ हैनं कौसल्यश्चाश्वलायनः पप्रच्छा भगवन् कुत एष प्राणो जायते कथमाजात्यस्मिन् शरीरे आत्मानं वा प्रविभज्य कथं प्रातिष्ठते केनोत्क्रमते कथं बाह्यमभिधत्ते कथमध्यात्ममिति तस्मै सहोवाच अतिप्रश्नान् पृच्छसि ब्रह्मिष्ठोऽसीति तस्मात् तेऽहं ब्रवीमि आत्मन एष प्राणो जायते यथैषा पुरुषेच्छाया
ఏతస్మిన్నేతదాతతం మనోకృతే నాజాత్యస్మిన్ శరీరే యథా సమ్రాడే వాధికృతాన్ వినియుంక్త ఏతాన్ గ్రామానధితిష్ఠస్వేతి ఏవమేవైష ప్రాణ ఇతరాన్ ప్రాణాన్ పృథక్ పృథగేవ సన్నిధత్తే పాయూపస్థే పానం చక్షుశ్రోత్రే ముఖనాసికాభ్యాం ప్రాణస్వయం ప్రాతిష్ఠతే మధ్యే తు సమానః ఏష హ్యేతద్ధుతమన్నం సమన్నయతి తస్మాదేతాః సప్తార్చిషో భవంతి హృది హ్యేష ఆత్మా అత్రైతదేకశతం నాడీనాం తాసాం శతం శతమేకైకస్యాద్వాసప్తతిర్ద్వాసప్తతిః ప్రతిశాఖా నాడీ సహస్రాణి భవంత్యాసు వ్యానశ్చరతి అథైకయోర్ధ్వబుదానః పుణ్యేన పుణ్యం లోకం నయతి పాపేన పాపముభాభ్యామేవ మనుష్యలోకం ఆదిత్యో హవై బాహ్యః ప్రాణ ఉదయత్యేష హ్యేనం చాక్షుషం ప్రాణమనుగృహ్ణానః పృథివ్యాం యా దేవతా సైషా పురుషస్యాపానమవష్టభ్యాంతరా యదాకాశः స సమానో వాయుర్వ్యానః తేజో హవా బబుదానస్తస్మాదుపశాంతతేజాః పునర్భవమింద్రియైర్మనసి సంపద్యమానైః యచ్చిత్తస్తేనైష ప్రాణమాయాతి ప్రాణస్తేజసా యుక్తః సహాత్మనా యథా సంకల్పితం లోకం నయతి య ఏవం విద్వాన్ ప్రాణం వేద నహాస్య ప్రజా హీయతే మృతో భవతి తదేష శ్లోకః ఉత్పత్తిమాయతిం స్థానం విభుత్వం చైవ పంచధా అధ్యాత్మం చైవ ప్రాణస్య విజ్ఞాయామృతమశ్నుతే విజ్ఞాయామృతమశ్నుత ఇతి అథ హైనం సౌర్యాజనీ గార్గ్యః పప్రచ్ఛ భగవన్నేతస్మిన్ పురుషే కాని స్వపంతి కాన్యస్మిన్ జాగ్రతి కతర ఏష దేవః స్వప్నాన్ పశ్యతి కస్యైతత్ సుఖం భవతి కస్మిన్ సర్వే సంప్రతిష్ఠితా భవంతీతి తస్మై సహోవాచ యథా గార్గ్యమరీచయోర్కస్యాస్తం గచ్చతః సర్వా ఏతస్మిన్ తేజోమండలే ఏకీభవంతి తాః పునః పునరుదయతః ప్రచరంత్యేవం హవై తత్సర్వం పరే దేవే మనస్యేకీభవతి తేన తర్హ్యేష పురుషో న శృణోతి న పశ్యతి న జిఘ్రతి న రసయతే న స్పృశతే నాభివదతే నాదత్తే నానందయతే న విసృజతే నేయాయతే స్వపితీత్యాచక్షతే ప్రాణాగ్నేవ హేతస్మిన్ పురే జాగ్రతి గార్హపత్యో వా ఏషోపానో వ్యానోన్వాహార్యపచనో యద్గార్హపత్యాత్ ప్రణీయతే ప్రణయనాదాహవనీయః ప్రాణః యదుచ్ఛ్వాస నిశ్వాస వేతావాహుతి సమన్నయతీతి స సమానః మనోహవావ యజమాన ఇష్టఫలమేవోదానః సయేనై యజమానమహరహర్బ్రహ్మ గమయతి అత్రైష దేవః స్వప్నే మహిమానమనుభవతి యద్దృష్టం దృష్టమనుపశ్యతి శ్రుతం శ్రుతమేవార్థమనుశృణోతి దేశదిగంతరైశ్చ ప్రత్యనుభూతం పునః పునః ప్రత్యనుభవతి దృష్టం చ దృష్టం చ శ్రుతం చ శ్రుతం చానుభూతం చాననుభూతం చ సచ్చాసచ్చ సర్వం పశ్యతి సర్వః పశ్యతి స యదా తేజసాభిభూతో భవతి అత్రైష దేవః స్వప్నాన్న పశ్యత్యథైతదస్మిన్ శరీరే ఏతత్ సుఖం భవతి స యథా సౌమ్యవయాగ్సి వాసో వృక్షం సంప్రతిష్ఠంతే
एवं ह वै तत्सर्वं परे आत्मनि सम्प्रतिष्ठते। पृथिवी च पृथिवीमात्रा चापश्चापो मात्रा च तेजश्च तेजो मात्रा च वायुश्च वायुमात्रा चाकाशश्चाकाशमात्रा च चक्षुश्च द्रष्टव्यं च श्रोत्रं च श्रोतव्यं च घ्राणं च घ्रातव्यं च रसश्च रसयितव्यं च त्वक् च स्पर्शयितव्यं च वाक् च वक्तव्यं च हस्तौ चादातव्यं चोपस्थश्चानन्दयितव्यं च पायुश्च विसर्जयितव्यं च पादौ च गन्तव्यं च मनश्च मन्तव्यं च बुद्धिश्च बोद्धव्यं चाहङ्कारश्चाहङ्कर्तव्यं च चित्तं च चेतयितव्यं च तेजश्च विद्योतयितव्यं च प्राणश्च विधारयितव्यं च येष हि द्रष्टा स्प्रष्टा श्रोता घ्राता रसयिता मन्ता बोद्धा कर्ता विज्ञानात्मा पुरुषः स परे अक्षरे आत्मनि सम्प्रतिष्ठते। परमेवाक्षरं प्रतिपद्यते स यो ह वै तदच्छायमशरीरमलोहितं शुभ्रमक्षरं वेदयते यस्तु सौम्या स सर्वज्ञः सर्वो भवति तदेष श्लोकः। विज्ञानात्मा सह देवैश्च सर्वैः प्राणाभूतानि सम्प्रतिष्ठन्ति यत्र तदक्षरं वेदयते यस्तु सौम्य स सर्वज्ञः सर्वमेवाविवेशेति। अथ हैनं शैब्यः सत्यकामः पप्रच्छ स यो ह वै तद्भगवन्मनुष्येषु प्रायणान्तमोङ्कारमभिध्यायीत कथमम्बावसतेन लोकं जयतीति। तस्मै स होवाच एतद्वै सत्यकामपरं चापरं च ब्रह्म यदोङ्कारः तस्माद्विद्वानेतेनैवायतनेनैकतरमन्वेति। स यद्येकमात्रमभिध्यायीत स तेनैव संवेदितस्तूर्णमेव जगत्यामभिसम्बध्यते। तमृचो मनुष्यलोकमुपनयन्ते स तत्र तपसा ब्रह्मचर्येण श्रद्धया सम्पन्नो महिमानमनुभवति। अथ यदि द्विमात्रेण मनसि सम्पद्यते सोऽन्तरिक्षं यजुर्भिरुन्नीयते सोमलोकम् स सोमलोके विभूतिमनुभूय पुनरावर्तते। यः पुनरेतं त्रिमात्रेणोमित्येतेनैवाक्षरेण परं पुरुषमभिध्यायीत स तेजसि सूर्ये सम्पन्नः यथा पादोदरस्त्वचा विनिर्मुच्यत एवं ह वै स पाप्मना विनिर्मुक्तः स सामभिरुन्नीयते ब्रह्मलोकम् स एतस्माज्जीवघनात् परात् परं पुरिशयं पुरुषमीक्षते। तदेतौ श्लोकौ भवतः तिस्रो मात्रा मृत्युमत्यः प्रयुक्ता अन्योन्यसक्ता अनविप्रयुक्ताः क्रियासु बाह्याभ्यन्तरमध्यमासु सम्यक् प्रयुक्तासु न कम्पते ज्ञः। ऋद्भिरेतं यजुर्भिरन्तरिक्षं सामभिर्यत्तत्कवयो वेदयन्ते तमोङ्कारेणैवायतनेनान्वेति विद्वान् यत्तच्छान्तमजरममृतमभयं परं चेति। अथ हैनं सुकेशा भारद्वाजः पप्रच्छ भगवन् हिरण्यनाभः कौसल्यो राजपुत्रः मामुपेत्यैतं प्रश्नमपृच्छत। षोडशकलं भारद्वाजपुरुषं वेत्थ तमहं कुमारमब्रवन्नाहमिमं वेद। यद्यहमिममवेदिशं कथन्ते नावक्ष्यमिति। समूलो वा एष परिशुष्यति यो नृतमभिवदति तस्मान्नार्हाम्यनृतं वक्तुम्।
स तूष्णीमेव रथमारुह्य प्रवव्राजा तन्त्वा पृच्छामि क्वासौ पुरुष इति। तस्मै सहोवाच इहैवान्तः शरीरे सौम्य स पुरुषो यस्मिन्नेताः षोडशकलाः प्रभवन्तीति। स ईक्षाञ्चक्रे कस्मिन्नहमुत्क्रान्ते उत्क्रान्तो भविष्यामि कस्मिन् वा प्रतिष्ठिते प्रतिष्ठास्यामीति। स प्राणमसृजता प्राणाच्छ्रद्धां खं वायुर्ज्योतिरापः पृथिवीन्द्रियं मनः अन्नमन्नाद्वीर्यं तपो मन्त्राः कर्मलोका लोकेषु नाम च। स यथेमानद्यस्यन्दमानाः समुद्रायणाः समुद्रं प्राप्यास्तं गच्छन्ति भिद्येते तासां नामरूपे समुद्र इत्येवं प्रोच्यते। एवमेवास्य परिद्रष्टुरिमाः षोडशकलाः पुरुषायणाः पुरुषं प्राप्यास्तं गच्छन्ति भिद्येते चासां नामरूपे पुरुष इत्येवं प्रोच्यते। स ह्येषो कलो मृतो भवति तदेष श्लोकः। अरा इव रथनाभौ कला यस्मिन् प्रतिष्ठिताः तं वेद्यं पुरुषं वेद यथा मावो मृत्युः परिव्यथा इति। तान् होवाचैतावदेवाहमेतत्परं ब्रह्म वेद नातः परमस्तीति। तेतमर्चयन्तस्त्वं हि नः पिता योऽस्माकमविद्यायाः परं पारं तारयसीति। नमः परमऋषिभ्यो नमः परमऋषिभ्यः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुपागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरि ओम।